यस्तु सर्वाणि यस्तु सर्वाणि यस्तु सर्वाणि यस्तु सर्वाणि भूतान्यात्मन्येव यस्तु सर्वाणि भूतान्यात्मन्येव यस्तु यस्तु सर्वाणि भूतान्यात्मन्येव यस्तु सर्वाणि भूतान्यात्मन्येव यस्तु सर्वाणि भूतान्यात्मन्येव यस्तु सर्वाणि भूतान्यात्मन्येव पश्यति भूतान्यात्मन्येवानुपश्यति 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 यस्तु सर्वाणि भूतान्यात्मन्ये पश्यति यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति ततः आत्मा
न आत्मानं ततो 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 न विजोगुप्सते आत्मानं ततो न विजोगुप्सते आत्मानं ततो न विजोगुप्सते आत्मानं ततो न विजोगुप्सते थोड़ा छोड़ा तो शु हो जाता है इसलिए छोड़ना नहीं वहां सर्वभूत शुचात्मानं सर्वभूतेषु चात्मानं ततो न विजुगुप्सते सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते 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 यस्तु सर्वा सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति